श्रीभ्रमराम्बाष्टकम् चाञ्चल्यारुणलोचनाञ्चितकृपां चन्द्रार्कचूडामणिं चारुस्मेरमुखां चराचरजगत्संरक्षिणीं तत्पदां चञ्चम्पकनासिकाग्रविलसन्मुक्तमणिरञ्चितां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कस्तूरीतिलकाञ्चिते दुविलत्स्प्रोद्भासिफालस्थलीं कर्पूरद्रवमिश्च चूर्ण कदिरामोद्दोलसटीटिकां लोलापाङ्गतरङ्गितैरधिकृपा सारै नतानन्दिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। राजन्मत्तमरालमन्दगमनां राजीवपत्रेक्षणां राजीवप्रभवादिदेवमकुटे राजत्पादम्बोरुहं राजीवायतपत्रमण्डितकुचां राजाधिराजेश्वरीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। षट्ताराङ्गणदीपिकां शिवसतीं षष्ठैरिवर्गापहां षट्चकान्तरसंस्थितां वरसुधां पद्योगिनीवेष्टितां षट्ककाञ्चितपादुकाञ्चितपदां षड्भागां षोडशीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। श्रीनाथादृतपालितत्रिभुवनां श्रीचक्रसञ्चारिणीं गानासक्तमनोजयौवनलसत् द्वन्द्वर्गकन्याधृतां दीनानामतिवेलभाग्यजननीं दिव्याम्बरालङ्कृतां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। लावण्याधिकभूषिताङ्गलतिकां लाक्षालसद्रग्रिणीं सेवायातसमस्तदेववनिता सीमन्तभूषान्वितां भावोल्लासवशीकृतप्रियतमां भण्डासुरच्छेदिनां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। धन्यां सोमविभावनीयचरितां दाराधरश्यामलां मुन्याराधनमोदिनीं सुमनसां मुक्तिप्रदानव्रतां कन्यापूजन सुप्रसन्नहृदयां काञ्चीलसन्मध्यग्रां श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। कर्पूरागुरु कुङ्कुमाङ्कितकुचां कर्पूरवर्णस्थितां कृष्टोत्कृष्टसुकृष्टकर्मदहनां कामेश्वरीं कामिनीं कामाक्षीं करुणारसार्द्रहृदयां कल्पान्तरस्थायिनीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। गायत्रीं गरुडध्वजां गगनगां गान्धर्वगानप्रियां गम्भीरां गजगामिनीं गिरिसुतां गन्धाक्षतालाङ्कृतां गङ्गागौतम गर्गसुन्नतपदां गाङ्गौतमीं गोमतीं श्रीशैलस्थलवासिनीं भगवतीं श्रीमातरं भावये। इति श्रीमच्छङ्कर आचार्य कृतश्री भ्रमराष्टकम्।